वतात्मजं महाबलं रामं भक्तं सुरार्चितं यः पठेत् प्रतिदिनं स्तोत्रं सर्वपापैः प्रमुच्यते। हृदयानन्दं सूर्यकोटिप्रकाशकं दुष्टदैत्यविनाशं च नमामि हनुमत्प्रभुम्। बाले लीलाविहारं तं गिरिशृङ्गाधिरोहिणं फलमुद्यम्य भक्षन्तं दृष्टा देवाः प्रहर्षिता। रक्षोभिः सर्वतो घोरैरप्यभेद्यो महाबलः। सीताशोकहरं दृष्ट्वा वृक्षमूलोपवेशिनं प्रणामं कृतवान् भक्त्या रामदूतं मनस्विनं। शक्तिसिन्धुं ज्ञाननिधि भक्तिभावैकसागरम् स्मरणात्यस्य मर्त्यानां नश्यन्ति भवबन्धना। राम नामतं नित्यं राम ध्यानपरायणं रामचन्द्रपदाम्भोजं हृदि बिभ्रत् सदा प्रभुम्। अष्टसिद्धिनवनिधेः दातारं भक्तवत्सलं याचितं येन किञ्चिद्वै तत्सर्वं प्राप्यते ध्रुवम्। भीमरूपं धरन्तं च गिरिशृङ्गं करे स्थितं लक्ष्मणप्राणदातारं वन्दे तं परमेश्वरम्। यस्य प्रसादमात्रेण सर्वविद्या प्रकाशते यस्य स्मरणमात्रेण सङ्कटानि विनश्यति। शत्रूणां भयदं शान्तं मित्राणाम् अभयप्रदं नमामि हनुमन्तं तं सर्वकालं सुलक्षणम्। सङ्कटहन्न हनुमान् स्तुतिर्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति रामलोके महीयते। श्रीरामचन्द्रचरणे यः सदा भक्तिमान् भवेत् हनुमान् प्रीयतां तस्य जयते स धनुर्धरः।